प्रिय भक्तों, भगवान शिव सृष्टि के पालनहार और संहार करता है। वे अपने भक्तों की हर समस्या का समाधान करते हैं और उनके जीवन से दुख, दारिद्रता और संकटों को दूर कर देते हैं। जो भी भक्त सच्चे मन से शिव की पूजा अर्चना और उनके महामंत्रों का जाप करता है, उसे धन, सुख, समृद्धि और सफलता की प्राप्ति होती है। इसलिए प्यारे भक्तों, आज हम आपको भगवान शिव का धन प्राप्ति एक ऐसा महामंत्र बताने जा रहे हैं, जिस मंत्र के नियमित 108 बार जाप करने मात्र से ही आपको जीवन में सुख समृद्धि प्राप्त होगी और आपको अथाह धन की प्राप्ति होगी। इसलिए प्यारे भक्तों, इस मंत्र का नियमित 108 बार जाप अवश्य करें और पूरी श्रद्धा के साथ करें। आप इस वीडियो को अपने मोबाइल फ़ोन पर चलाकर अपने घर, दुकान या ऑफिस में छोड़ दें। ऐसा करने से आपके सभी स्थानों पर भगवान शिव की असीम कृपा बनी रहेगी और आपके जीवन से दारिद्रता हमेशा के लिए समाप्त हो जाएगी। जितने भी कष्ट अभी तक आपके जीवन में आए हैं, वह हमेशा के लिए समाप्त हो जाएंगे और आपको सिर्फ खुशियाँ ही प्राप्त होंगी। इसलिए प्यारे भक्तों, इस मंत्र को साधारण समझने की गलती बिल्कुल भी ना करें। अगर आप भगवान शिव का आशीर्वाद प्राप्त करना चाहते हैं तो आप इस वीडियो को लाइक और चैनल को सब्सक्राइब जरूर कर दीजिए और कमेंट बॉक्स में हर हर महादेव अवश्य लिख दीजिए। तो चलिए भक्तों, मंत्र का जाप करना प्रारंभ करते हैं। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तनु शिवः प्रचोदयात्। ओम नमः धन दाय च विद्महे
ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्।
च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः
शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः
च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नः शिवः
शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय
च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धनदाय च विद्महे ऋणमुक्ताय धीमहि तन्नो
शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः
च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो
शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः
दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः
शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः
च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्। ॐ नमः धन्दाय च विद्महे ऋणमुक्ताय धीमहि तन्नो शिवः प्रचोदयात्।